नमो नमः। अस्मिन् संसारे सर्वदा एव अनुकूला परिस्थितिः न वर्तते जनानां कृते। परिस्थित्यनुसारं ते परिवर्तनशीलाः भवन्ति। पुनश्च यदि बहु असौविध्यकारणात् अनेकासु असौविध्यकारणात् अनेक प्रकारेभ्यः असुविधाकारणेभ्यः यदि कश्चित् जनः मित्रस्य समीपे विपदि एव शरणापन्नः भवति, यदि कश्चित् मित्रं भवतु, यदि शरणापन्नं भवति तदा शरणागतस्य रक्षा एव मित्रं करोति। शरणागतस्य कृते मित्रं न दुःखं करोति। दुर्गतिसमये एव मित्रस्य सुरक्षा महात्मा करोति, धर्मात्मा करोति, पवित्रात्मा करोति। सः स्वार्थं न एव चिन्तयति, सर्वदा हितकारकः भवति। अतः विपदि एव मित्रस्य कृते अन्येषां कृते अपि ये शरणागताः सन्ति, यानि मित्राणि शरणागतानि सन्ति, यः सज्जनः शरणागतः अस्ति तस्य हितार्थं अपि अस्माभिः चिन्तनीया इति कथनं पञ्चतन्त्रे एव कथितमस्ति। एतत् बहु चिन्तनीयं, बहु सुन्दरवचनं, रमणीयवचनम् अस्माभिः चिन्तनीयमिति श्लोके भवन्तः पश्यन्तु। शरणागतेन सार्धं विपदपि तेजस्विना श्लाघ्यः शरणगतेन सार्धं विपदपि तेजस्विना श्लाघ्यः। तेजस्वी जनाः विपदि अपि पराक्रमिणः जनाः एव